ईशश्च नारायणः विदिशश्च नारायणः ऊर्ध्वश्च नारायणः एतत् यजुर्वेदशिरोयोधीति नमैरि पश्चात् नारायणायेत्युपरिष्टात् गोमित्येकाक्षरम् नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदम् यो वै नारायणस्याष्टाक्षरं पदमध्येति पुण्डरीकं विज्ञानघनम् तस्मात् तटिदाभमात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो रूपमकार परब्रह्मो एतदधादित्याभिमुखो धीयानाम् पञ्चमातको ममातकाग्रमुच्यते सर्ववेदपारायण पुण्यमुल्लभते नारायणसायुज्यमवाप्नोति नारायणसायुज्यमवाप्नोति य एवं वेद इत्युपनिषदो सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ एतत्सामगायन्न अहमन्नमहमन्नमहमन्नम् अहमन्नादो अहमन्नादो अहमन्नादः अहग्गोश्लोककृतः गोश्लोककृतः गोश्लोककृत तेभ्यो अमृतस्य नाभायि यो मा ददाति सैरेव मा अहमन्नमन्नमदन्तमाद्मि अहं विश्वं भुवनमपदो ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद सभूमिं विश्वतो वृत्वा अत्यधिष्ठत्तथां गुणं गृहये वेदगं सर्वं यद्भूतं यवात्मनः ततो विश्वं यक्रामतो साधनानधने अभि तस्माद् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत चक्षुः सूर्यो अजायत मुखारिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् द्योत्समवर्तताम् पद्भ्यां भूमिर्दिह श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु परं विद्वान् हृदयः भवति नान्यः पन्था अयनाय विद्या